श्री शनि सहस्रनाम स्तोत्रम विनियोगः। अस्य श्री शनि सहस्रनाम स्तोत्रम मंत्रस्य कश्यप ऋषिः अनुष्टुप छन्दः शनैश्चरो देवता संवीजं नम शक्तिः मम कीलकं शनि प्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः, मंदगतये तर्जनीभ्यां नमः, अधोक्षजाय मध्यमाभ्यां नमः, शौरये अनामिकाभ्यां नमः, शुष्कोदराय कनिष्ठिकाभ्यां नमः, छायात्मजाय करतलपृष्ठाभ्यां नमः, शनैश्चराय हृदयाय नमः, मंदगते शिरसे स्वाहा, अधोक्षजाय शिखायै वखट्, शौरये कवचाय हुम्, शुष्कोदराय नेत्रत्रयाय वखट्, छायात्मजाय अस्त्राय फट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् चपासनो गृध्रधरस्तु नीलः, प्रत्यङ्मुखः काश्यपगोत्रजातः, सशूलचापे सुगदाधरोऽभ्यात्, सौराष्ट्रदेशप्रभश्च शौरिः, नीलाम्बरो नीलवपुः किरीटी, गृध्रासनस्थो विक्रान्तनानश्च, केयूरहारिधि विभूषिताङ्गस्तानमस्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः, अघोररूपोऽतिदीर्घकायो शेषभयानकः, अनन्तो अन्नदाता चास्वस्थमूलजपे प्रियः, अतिसम्पत्प्रदो मोघः, अन्त्यस्तुत्या प्रकोपितः, अपराजितो अद्वितीयः, अतितेजो भयप्रदः, अष्टमस्तो जननिभः, अखिलात्मार्कनन्दनः, अतिदारुण अक्षोभ्यः, अप्सरोभिः प्रपूजितः, अभीष्टफलदोरिष्टमथनो मरपूजितः, अनुग्राह्यो अप्रमेय पराक्रमविभीषणः, असाध्ययोगो अखिल दोषघ्नः अपराकृतः, अप्रमेयोऽतिसुखदः अमराधिपपूजितः, अवलोकात् सर्वनाशः अश्वत्थामधीरायुधः, अपराधसहिष्णुश्च अश्वत्थामसुपूजितः, अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च, अवलोकात् सर्ववन्ध्यः अक्षीणकरुणानिधिः, अविद्यामूलनाशश्च अक्षय्यफलदायकः, आनन्दपरिपूर्णश्च आयुष्कारक एव च, आश्रितेष्टार्थवरदः आदिव्याधिहरोऽपि च, आनन्दमय आनन्दकरो आयुधधारकः, आत्मचक्राधिकारी च आत्मस्त्वत्युपरायणः, आयुष्करो आनुपूर्व्यः आतायत्तजगत्प्रियः, आत्मनामजप्रपीतः आत्माधिकफलप्रदः, आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः, आपद्बान्धव आनन्दरूपो आयो प्रदोऽपि च, आकर्णपूर्णचापश्च आत्मोऽधिष्टद्विजप्रदः, आनुकूल्यो आत्मरूप प्रतिमादान सुप्रियः, आत्मा रामो आदिदेवो आपन्नार्तिविनाशनः, इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः, इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः, इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः, इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः, इहामुत्रेष्टफलदः इन्दिरारमणार्चितः,
इंद्रियो ईश्वर प्रीतः ईषणात्रयवर्जितः उमा स्वरूपोद्बोध्यः उषना उत्सव प्रियः उमा देव्यर्चने प्रीतः उच्चस्थोच्च फलप्रदः उरु प्रकाशो उच्चस्थ योगदः उरु पराक्रमः ऊर्ध्वलोकादि संचारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षर पूजितः ऋषि प्रोक्त पुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेद वन्द्यो ऋग्रूपी ऋजुमार्ग प्रवर्तकः तुलितोद्धारको लूत भवपाश प्रभञ्जनः लोकार रूपको लब्धर्म मार्ग प्रवर्तकः एकाधिपत्य साम्राज्य प्रदो एनोगनासनः एकपाद्येकोनविंशतिमास भुक्तिदः एकोनविंशतिवर्षदशो एणाङ्क पूजितः ऐश्वर्यफलदो ऐन्द्रैरावत सुपूजितः ओंकार जप सुप्रीतः ओंकार परिपूजितः ओंकार बीजो औदार्य हस्तो औन्नत्यदायकः औदार्य गुण औदार्य शीलो औघधकारकः कर पंकज सन्नद्धन धनुश्च करुणानिधि काल कठिन चित्तश्च कालमेघ समप्रभ किरीटी कर्म कर्तकार्या काल सहोदरः कालांबरः काकवाह कर्मठः काश्यपान्वय कालचक्र प्रभेदी च कालरूपी च कारणः कार्यमूर्ति कालभरतां किरीट मुकुटोज्ज्वलः कार्यकारण कालज्ञः कांचना भरतान्वितः कालदृष्टः क्रोधरूपः कराली कृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्ण गोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मज संभवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोदधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तश्च सर्वपीडानिवारकः कृष्णगोदानशान्तश्च सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणशद्दुः सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानश्च सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णश्च कृन्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुः कृष्णकेतो कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्ट क्रूरभाव क्रूरदृष्ट कुरूपि च कमलापतिः संसेव्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनः सुप्रियः कामधेनु समाराध्य कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराज सुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंश सुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकानात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतखण्डनः खङ्गधरः खेचरपूजितः खराशुतनयश्चैव खगानां पतिवाहनः गोसेवा शक्तहृदयः गोचरस्थानदोषहृदय ग्रहाराश्याधिपश्चैव ग्रहराज महाबलः गृध्रबाहो ग्रहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो घर्मी घनकृपान्वितः घननीलाम्बरधरो दादिवर्णसुसङ्गितः चक्रवर्ती समाराध्य चन्द्रमत्या समर्चितः
चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्रछत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तिविमुखो जम्भारि परिपूजितः जम्भारिवन्द्यो जयदो जगज्जन्मनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झरझरे कृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकश्च टङ्कितेन स्तवोत्तमो रविः टङ्कारकारश्चैव टिड्कृतो टाम्भदप्रिय ठकारमय सर्वस्वः ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरुकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी साकिनी भूत सर्वोपद्रवकारकः डाकिनी साकिनी भूत सर्वोपद्रवनाशकः ढकाररूपो डाम्भिको णकार जपस्सुप्रियः णकारमयमन्त्रार्थः णकारेकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमय सर्वस्वः णकारेकपरायणः तर्जनीघृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रियीमय वपुर्धरः तपस्वी तपसा दग्धदेह ताम्राधरस्तथा त्रिकालवेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः त्रसाकरः तिलतैलप्रियस्तथा तेलान्न सन्तुष्टमना तिलदानप्रियस्तथा इति शनिसहस्रनो नाम स्तोत्रम् प्रथमं भागं सम्पूर्णम्। ॐ श्री शनिसहस्रनाम स्तोत्रम् विनियोगः। अस्य श्री शनिसहस्रनाम स्तोत्रं मंत्रस्य कश्यप ऋषिः अनुष्टुप छन्दः शनैश्चरो देवता संवीजं नम शक्तिः मम कीलकं शनि प्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः शौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मंदगते शिरसे स्वाहा अधोक्षजाय शिखायै वखट शौरये कवचाय हुं शुष्कोदराय नेत्रत्रयाय वखट छायात्मजाय अस्त्राय फट भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् चपासनो ग्रद्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापे सुगदाधरोऽभ्यात् सौराष्ट्रदेशप्रभश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विक्रान्तनानश्च केयूरहारिदिविभूषिताङ्गस्तानमस्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः अघोररूपोऽतिदीर्घकायो शेषभयानकः अनन्तो अन्नदाता शाश्वतमूलजपे प्रियः अतिसम्पत्प्रदो मोघः
अन्त्यस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो भयप्रदः अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्टमथनो मरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयोऽतिसुखदः अमराधिपपूजितः अवलोकात् सर्वनाशः अश्वत्थामधीरायुधः अपराधसहिष्णुश्च अश्वत्थाम सुपूजितः अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च अवलोकात् सर्ववन्ध्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रिस्तेष्टार्थवरदः आदिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्त्वत्युपरायणः आयुष्करो आनुपूर्व्यः आतायत्तजगत्र्यः आत्मनामजप्रपीतः आत्माधिकफलप्रदः आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः आपदबान्धव आनन्दरूपो आयो प्रदोऽपि च आकर्णपूर्णचापश्च आत्मोऽधिष्ठद्विजप्रदः आनुकूल्यो आत्मरूप प्रतिमादान सुप्रियः आत्मा रामो आदिदेवो आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इन्दिरारमणः प्रीतः इन्द्रवंशनृपार्चितः इहामुत्रेष्टफलदः इन्दिरारमणार्चितः इन्द्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः उमास्वरूपोद्बोध्यः उशना उत्सवप्रियः उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः तुलितोद्धारको लूत भवपाशप्रभञ्जनः लोकाररूपको लब्धर्ममार्गः प्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो हेनोगनासनः एकपाद्येकैकोनविंशतिमासभुक्तिदः एकोनविंशतिवर्षदशो एणाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्रैरावत सुपूजितः ओंकार जप सुप्रीतः ओंकार परिपूजितः ओंकार बीजो औदार्यहस्तो औन्नत्यदायकः औदार्य गुण औदार्य शीलो औघधकारकः करपङ्कज सन्नद्धन धनुश्च करुणानिधि कालः कठिनचित्तश्च कालमेघः समप्रभ किरीटी कर्मकर्त्कार्या कालसहोदरः कालाम्बरः काकवाह कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्ति कालभरतां किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चनाभरतान्वितः कालदृष्टः क्रोधरूपः कराली कृष्णकेतनः
कालात्मा कालकर्ताव कृतान्त कृष्ण गोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मज संभवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोदधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तश्च सर्वपीडानिवारकः कृष्णगोदानशान्तश्च सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणश्चद्दुः सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानश्च सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णश्च कृन्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुः कृष्णकेतो कृष्णदेह कृष्णाम्बरप्रियः क्रूरचेष्ट क्रूरभाव क्रूरदृष्ट कुरूपी च कमलापतिः संसेव्यः कमलो वपूजितः कामितार्थप्रदः कामधेनु पूजनः सुप्रियः कामधेनु समाराध्य कृपायुषविवर्धनः कामधेनु वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकानात् सर्वनाश कृष्णाङ्गदप्रियः खद्योतखण्डनः खङ्गधरः खेचरपूजितः खराशुतनयश्चैव खगानां पतिवाहनः गोसेवाशक्तहृदयः गोचरस्थानदोषहृदय ग्रहाराश्याधिपश्चैव ग्रहराजमहाबलः गृध्रबाहो ग्रहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो घर्मी घनकृपान्वितः घननीलाम्बरधरो दादिवर्णसुसङ्गितः चक्रवर्ती समाराध्य चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्र छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तिविमुखो जम्भारि परिपूजितः जम्भारिवन्द्यो जयदो जगज्जन्मनोहरः जगत्प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झरझरे कृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकश्च टङ्कितेन स्तवोत्तमो रविः टङ्कारकारश्चैव टिड्कृतो टाम्भदप्रियः ठकारमय सर्वस्वः ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरूकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी साकिनी भूत सर्वोपद्रवकारकः डाकिनी साकिनी भूत सर्वोपद्रवनाशकः ढकाररूपो डाम्भिको णकार जपस्सुप्रियः णकारमयमन्त्रार्थः णकारेकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमय सर्वस्वः णकारेकपरायणः तर्जनीघृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रिमय वपुर्धरः
तपस्वी तपसा दग्धदेह ताम्राधरस्तथा त्रिकालवेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः तृषाकरः तिलतैलप्रियस्तथा तेलान्न सन्तुष्टमना तिलदानप्रियस्तथा इति शनिसहस्रनो नाम स्तोत्रम् प्रथमं भागं सम्पूर्णम्। ॐ श्री शनिसहस्रनाम स्तोत्रम् विनियोगः। अस्य श्री शनिसहस्रनाम स्तोत्रं मन्त्रस्य कश्यप ऋषिः अनुष्टुप छन्दः शनैश्चरो देवता संवीजं नम शक्तिः मम कीलकं शनिप्रसादात् सिद्ध्यर्थे जपे विनियोगः। न्यासः शनिश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः शौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मंदगते शिरसे स्वाहा अधोक्षजाय शिखायै वखट शौरये कवचाय हुं शुष्कोदराय नेत्रत्रयाय वखट छायात्मजाय अस्त्राय फट भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् चपासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापे सुगदाधरोऽभ्यात् सौराष्ट्रदेशप्रभश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विक्रान्तनानश्च केयूरहारिदिविभूषिताङ्गस्तानमस्तु मे मन्दगतिः। ॐ अमिताभाष्यगहरः अशेषदुरितापः अघोररूपोऽतिदीर्घकायो शेषभयानकः अनन्तो अन्नदाता शाश्वतमूलजपे प्रियः अतिसम्पत्प्रदो मोघः अन्त्यस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो भयप्रदः अष्टमस्तो जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्टमथनो मरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयोऽतिसुखदः अमराधिपपूजितः अवलोकात् सर्वनाशः अश्वत्थामधीरायुधः अपराधसहिष्णुश्च अश्वत्थामसुपूजितः अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च अवलोकात् सर्ववन्ध्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रिस्तेष्टार्थवरदः आदिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्त्वत्युपरायणः आयुष्करो आनुपूर्व्यः आतायत्तजगत्र्यः आत्मनामजप्रपीतः आत्माधिकफलप्रदः आदित्यसम्भवो आर्तिर्भञ्जनो आत्मरक्षकः आपदबान्धव आनन्दरूपो आयो प्रदोऽपि च आकर्णपूर्णचापश्च आत्मोधिष्ठद्विजप्रदः आनुकूल्यो आत्मरूप
प्रतिमादान सुप्रियः आत्मा रामो आदिदेवो आपन्नार्ति विनाशनः इंदिरार्चितपादश्च इंद्रभोग फलप्रदः इंद्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इंदिरारमणः प्रीतः इंद्रवंशनृपार्चितः इहामुत्रेष्टफलदः इंदिरारमणार्चितः इंद्रियो ईश्वरप्रीतः ईषणात्रयवर्जितः उमास्वरूपोद्बोध्यः उषना उत्सवप्रियः उमादेव्यर्चने प्रीतः उच्चस्थोच्चफलप्रदः उरुप्रकाशो उच्चस्थ योगदः उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊनपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः तुलितोद्धारको लूत भवपाशप्रभञ्जनः लोकाररूपको लब्धर्ममार्गः प्रवर्तकः एकाधिपत्य साम्राज्यप्रदो ऐनोगनासनः एकपाद्येकैकोनविंशतिमासभुक्तिदः एकोनविंशतिवर्षदशो एणाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्रैरावत सुपूजितः ओंकार जप सुप्रीतः ओंकार परिपूजितः ओंकार बीजो औदार्यहस्तो औन्नत्यदायकः औदार्य गुण औदार्य शीलो औघदकारकः करपङ्कज सन्नद्धन धनुश्च करुणानिधि कालः कठिनचित्तश्च कालमेघः समप्रभ किरीटी कर्मकर्त्कार्या कालसहोदरः कालाम्बरः काकवाह कर्मठः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कार्यमूर्तिः कालभरतां किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चनाभरतान्वितः कालदृष्टः क्रोधरूपः कराली कृष्णकेतनः कालात्मा कालकर्ताव कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णहयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोदधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तश्च सर्वपीडानिवारकः कृष्णगोदानशान्तश्च सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणशद्दुः सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापद्युषुप्रियः कपिलाक्षीरपानश्च सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णश्च कृन्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुः कृष्णकेतो कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्ट क्रूरभाव क्रूरदृष्ट कुरूपि च कमलापतिः संसेव्यः कमलो वपूजितः कामितार्थप्रदः कामधेनुः पूजनः सुप्रियः कामधेनुः समाराध्य कृपायुषविवर्धनः कामधेनुवैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदानप्रियः कोणस्थ एव च कृष्णाङ्गमहिषीदानलोलुपः कामपूजितः क्रूरावलोकानात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतखण्डनः खङ्गधरः खेचरपूजितः
खराशुतनयश्चैव खगानां पतिवाहनः गोसेवा शक्तहृदयः गोचरस्थानदोषहृदय ग्रहाराश्याधिपश्चैव ग्रहराज महाबलः गृध्रबाहो ग्रहपतिः गोचरो गानलोलुपः घोरो घर्मो घनतमो घर्मी घनकृपान्वितः घननीलाम्बरधरो दादिवर्णसुसङ्गितः चक्रवर्ती समाराध्य चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तः चराचरहितप्रतः छायापुत्र छत्रधरः छायादेवी सुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्ति विमुखो जम्भारि परिपूजितः जम्भारिवन्द्यो जयदो जगज्जन्मनोहरः जगत्र प्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिषशास्त्रप्रवर्तकः झरझरे कृतदेहश्च झल्लरीवाद्य सुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकश्च टङ्कितेन स्तवोत्तमो रविः टङ्कारकारश्चैव टिड्कृतो टाम्भदप्रिय ठकारमय सर्वस्वः ठकारकृतपूजितः डक्कावाद्यप्रीतिकरः डमडुमरूकप्रियः डम्भरप्रभवो डम्भः डक्कानादप्रियङ्करः डाकिनी साकिनी भूत सर्वोपद्रवकारकः डाकिनी साकिनी भूत सर्वोपद्रवनाशकः ढकाररूपो डाम्भिको णकार जपस्सुप्रियः णकारमयमन्त्रार्थः णकारेकशिरोमणिः णकारवचनानन्दः णकारकरुणामयः णकारमय सर्वस्वः णकारेकपरायणः तर्जनीघृतमुद्रश्च तपसां फलदायकः त्रिविक्रममनुश्चैव त्रियीमय वपुर्धरः तपस्वी तपसा दग्धदेह ताम्राधरस्तथा त्रिकालवेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयः तृषाकरः तिलतैलप्रियस्तथा तेलान्न सन्तुष्टमना तिलदानप्रियस्तथा इति शनिसहस्रनो नाम स्तोत्रम् प्रथमं भागं सम्पूर्णम्।